स्वामिनारायणसिद्धान्तकारिकाः मङ्गलधारा मङ्गलम् मङ्गलं सहजानन्दः श्रीहरिर्मङ्गलं शुभम् मङ्गलं नीलकण्ठो हि स्वामिनारायणः सदा आदौ भक्त्यङ्गजन्मा गहनवनगतिर्नीलकण्ठस्वरूपे सिद्धान्तस्थापनार्थम् स्थितिमतिदयया सम्प्रदायप्रतिष्ठाम् कृत्वा यागा सहजसुखकरान् त्यागिनो मन्दिराणि प्राकट्यं ब्रह्मणि स्वं सकलजनहिते स्थापयन्धामयातः एको देवः स्वामिनारायणोऽयम् एको मन्त्रः स्वामिनारायणेति एको वेद्यः स्वामिनारायणोऽयम् पास्यः स्वामिनारायणो नः अक्षरपुरुषोत्तमवन्दना स्वामिनारायणं नौमि यक्षरपुरुषोत्तमं स्वामिनारायणौ नौमि यक्षरपुरुषोत्तमौ प्रमाणकारणं नौमि यक्षरपुरुषोत्तमौ मायामुक्ताधिपौ नौमि यक्षरपुरुषोत्तमौ सर्जनकारणं नौमि यक्षरपुरुषोत्तमौ सर्वान्तर्यामिणौ नौमि यक्षरपुरुषोत्तमौ जीवेश्वराधिपौनौमि यक्षरपुरुषोत्तमौ साधनशक्तिदौ नौमि यक्षरपुरुषोत्तमौ परममुक्तिदौ नौमि यक्षरपुरुषोत्तमौ प्रत्यक्षमङ्गलं नौमि यक्षरपुरुषोत्तमौ सुधाशास्त्रसुलेखार्थं येनाहं प्रेरितो मुदा नारायणस्वरूपं तं प्रणौमि प्रमुखं गुरुम् यज्ञपुरुषस्तवः सिद्धान्तपुष्पसुफलामृतदिव्यगन्धि यस्माद्वसन्ततिलकश्च वसन्तजन्मा रूढो हि यज्ञपुरुषो भुवि तत्त्ववृक्षश्च छन्दो वसन्ततिलका वरते सुगाने निश्चित त्यब्रह्म परब्रह्मस्वरूपतत्त्वम् शास्त्राच्च सद्गुरुमुखात् स्वधिया स युक्तिम् प्रायोजयत् सकलबुद्धिसु चातुरीं स्वाम् ब्रह्माक्षरस्य खलु डिण्डिमभव्यघोषे कोलाहलश्च कलहश्च कुकर्मघातः सोढः सुहासवदनेन प्रसादबुद्ध्या दुष्टा न क्वापि सरणि सिद्धान्तसत्यपरिरक्षणबद्धदृष्टेः ते पञ्चसाधुनियमाननु पञ्च दिव्या ब्रह्माक्षरं तदधिपो हरिकृष्णदेवः एवं समादरधृतं परमुक्तिवर्त्म ब्रह्माण्डजीवसकलभ्रमणाव्युदासे वार्तामुपासनपरां कुरुते नितान्तम् ऋद्भेदिनीं हृदय निर्झरणामृताढ्याम् अर्कागमावधितया गुरुगौरवेण गुरु गुरु ब्रह्माक्षरस्य पुरुषोत्तम श्रीवर्धमानपुरभोगवती तटस्थे वृत्तालयस्थितिमता हरिधामबद्धं गोचासने प्रमुखतीर्थकृताकृतानि क्रुता सारङ्गदुर्गनगरादिषु मन्दिराणि भिक्षाटनं प्रतिदिनं प्रभुरेकच्छत्रं पाषाणद्रव्यसुजनातिविरक्तकालः न्यूनश्च साधु हरिभक्तगणस्तथापि संस्थामहोयमकरोत् सुविरूढमूलाम् विश्वे युपासनविदे सुविकासहेतोर् आनन्दब्रह्म सततं सहजो हि योगी वात्सल्यमूर्तिसुखदश्च प्रसन्नचेतः स्वैक्येन दिव्यसुगुणैः परिचायितोऽस्ति नैकात्मनः परममोक्षपथं विनेतुं दीर्घे क्षणेन स्वदिया च विचक्षणोऽयम् उत्साहधैर्यकरुणारससन्निपातं योग्या मम गुरुं प्रमुखं चकार नारायणस्वरूपाभिध्यानम् नारायणस्वरूपोऽयं साक्षाद् ब्रह्माक्षरं गुरुः गुणाढ्यः प्रमुखः प्रेष्ठो भक्त्याभिध्यायते मया ब्रह्मासि सच्चिदानन्दो निर्विकल्पसमाधिमान् निरंशो निर्विकारोऽसि देहावस्थापरस्तथा अनादिकालतः सर्वमायिकोपादिवर्जितः पञ्चसु वर्तमानेषु नित्यमखण्डितस्थितिः स्थितप्रघ्नः परो योगी निवृत्तोऽसि प्रवर्तने ज्ञानवांश्च गुणातीतः प्रेष्ठोऽसि सर्वतो हरेः परमैकान्तिको भक्तो दिव्यभावरतः सदा निश्चयस्ते निरुत्थान निर्विकल्पकः ज्ञानयज्ञमयो नित्यम् श्रीहर्याग्नानुपालकः व्यत्येति त्वद्दिवारात्रम् भगवत्कीर्तनादिशो श्रीहरिपरभावघ्नः सेव्योऽपि भगवानिव वर्तसे त्वं सदा दासः स्वामीसेवकभावतः परमात्मस्वरूपस्य त्वं हि निश्चायको गुरुः अनादिकर्मजामाया त्वयैव तु विदार्यते यथावत्प्रभुमाहात्म्यम् धर्म एकान्तिकस्तथा ब्रह्मभावः स्वसङ्गेन प्रस्थाप्यते मदात्मनि दिव्योऽसि मद्गुरुः साक्षात् त्वं परब्रह्मधारकः मोक्षो ब्राह्मीस्थितिश्चैव कराग्रेते ते प्रसङ्गतः एवं ध्यात्वा त्वदाज्ञायाम् अनुवृत्तौ च वर्तनम् सर्वथा सर्वदा भूयात् प्रार्थये भद्रभावतः शुद्धभावेन यो भक्तो ब्रह्ममन्ता भवेद्